नमो नमः सर्वेभ्यः गणसदस्येभ्यः मम अभिनन्दनम्। अहं प्रणानन्दरथः वेलोर् इत्यतः स्वविचारान् प्रकटयितुम् इच्छामि। विषयस्तु अव्यभिचारिणी भक्तिः। श्लोकः एवमस्ति, मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समत्येतान् सगुणान् समत्येतान् ब्रह्म भूयाय कल्पते। पुनः वदामि, मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतान् ब्रह्म भूयाय कल्पते। अत्र मांग अर्थात ईश्वरः, यः अर्थात यः भक्तः ईश्वरं नंदनंदन श्रीकृष्णं विष्णुं अभ्यभिचारेण भक्त्या, अभ्यभिचारेण अर्थात निरंतरता इति भावः, यत्र चिंतनसमये मनः अत्र तत्र न गच्छति अर्थात स्थिरभावेन, कदाचित् कृष्णे भक्तिः, कदाचित् हनुमति, कदाचित् दुर्गायाम् एवं न, यः परमेश्वरे एव, परमेश्वरस्य एकस्मिन् रूपे एव, यः स्वमतिं निदधाति, यस्य मनसि एकं सद्विप्राः बहुधा वदन्ति इति भावः वर्तते, यः सर्वेषु देवेषु एकरूपम् एव पश्यति, यस्य मनसि एवं भूतः भावः वर्तते, यस्य मनसि एवं भूता भक्तिभावना एव संवर्तते, यतादृशः भक्तिमान् नरः एव। त्रीणि गुणान् सत्रजतमैति त्रिगुणान् एव अतीत्य ब्रह्मणः भावं बोधुं, ब्रह्मणः ज्ञानं सम्प्राप्तुं, ब्रह्मणः विषये सम्यक्तया ज्ञातुम् एव समर्थः भवति। ब्रह्मविद् ब्रह्मैव भवति। यदा अस्माकं मनसि ब्रह्मविषये ज्ञानं वर्तते, ईश्वरस्य स्वरूपविषये सम्यक् ज्ञानं वर्तते, षोडशपदार्थानां विषये सम्यक् ज्ञानं वर्तते, जागतिकवस्तूनां विषये नित्यनित्यविषये एव यदा लोकानां मनसि भक्तस्य मनसि भावः वर्तते, सम्यक् विवेकः सञ्जायते, तदा एतादृशः भक्तः एव ब्रह्मत्वं प्राप्तुम्, ईश्वरत्वं प्राप्तुम्, ईश्वरस्य दयां प्राप्तुम्, ईश्वरस्य सामीप्यं प्राप्तुम् एव समर्थयति। अतः अत्र अभ्यभिचारिण्याः भक्त्याः एव प्रशंसा क्रियते। सर्वेषां भक्तानां मनुष्यः एव एतादृशी भक्ति एव भवेत्। यदा भक्तो एव स्थिरता वर्तते तदा एकाग्रता भवति, यत्र एकाग्रता तत्र एव सिद्धिः। पुनः श्लोकं वदामि, मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतान् ब्रह्म भूयाय कल्पते। नमो नमः, नमो नमः।